गन्धर्वगानम्। आरब्धं कार्यं परित्यक्तुम् अनिच्छन् त्रिविक्रमः पुनरपि वृक्षस्य समीपं गत्वा शाखायां लम्बमानं शवं स्कन्धे आरोप्य यथा पूर्वं मौनं श्मशानाभिमुखं प्रस्थितवान्। तदा शवान्तर्गतः वेतालः अवदत्, हे राजन्, एतादृशे अन्धकारे भवता किं साधनीयम् इति कठोरदीक्षा स्वीकृता इत्यंशः मया तु न ज्ञायते। राज्यपालकः, भवान् स्वस्मात् अधिकं शक्तिशालिनम् अपरं महाराजं सम्मुखीकर्तुम् इच्छन् अगोचरशक्तिसम्पादनार्थं प्रयत्नं करोति उत अन्यान् महाराजान् सर्वान् जित्वा चक्रवर्ती भवितुम् इच्छति। यः लौकिकसुखं ख्यातिं च इच्छति तेन वास्तविकजीवनम् अपि चिन्तनीयमस्ति। हितं किम् अहितं किम् इति ज्ञातुं तस्य विवेचनाशक्तिः आवश्यकी। अन्यथा यः आध्यात्मिकचिन्तनेन तात्विकविषये च आसक्तः भवति सः आत्मना कष्टेन सम्पादितम् अपि अन्येभ्यः दत्तवान् भवति कदाचित्। अत्र उदाहरणरूपेण देवशर्मा नामकस्य युवकस्य कथां श्रावयामि। मार्गायासपरिहार्थं तां श्रद्धया शृणोतु तावत् इति। अनन्तरं वेतालेन कथा आरब्धा। देवशर्मा नाम युवकः विशालदेशे कस्मिंश्चित् कुग्रामे आसीत्। तस्य सङ्गीतविदुषां परिवारः आसीत्। तस्य पितामहः वीणावादने, पिता गीतगाने च प्रसिद्धौ आस्ताम्। अतः बाल्यतः एव देवशर्मणः सङ्गीते आसक्तिः वर्धिता। तस्य बाल्ये एव मातापितरौ दिवङ्गतौ। अतः देवशर्मा स्वगृहे स्थितानां ताडपत्राणाम् अध्ययनं, सङ्गीताभ्यासं च कुर्वन् अपारं सङ्गीतज्ञानं सम्पादितवान्। एवं सति अनिरीक्षिततया विशालदेशस्य आस्थानसङ्गीतविद्वान् दिवङ्गतः। सङ्गीतस्पर्धाम् आयोज्य तत्र एतावत्पर्यन्तम् अपि येन केनापि अश्रुतं रागं यः गायति सः आस्थानपण्डितस्थाने योजनीयः इति महाराजः निर्णीतवान्। अतः राजधान्याम् आयोजितायां सङ्गीतस्पर्धायां सर्वे भागं वहेयुः इति राजा देशे सर्वत्र उद्घोषणं कारितवान्। उद्घोषणस्य वार्तां ज्ञात्वा देवशर्मा चिन्तितवान् यत् जनानां पुरतः मम प्रतिभां प्रदर्शयितुं एषः योग्यः अवकाशः प्राप्तः इति। अतः सः राजधानीं प्रति प्रस्थितवान्। अनन्तरदिने मध्याह्नसमये कश्चित् अग्रहारं प्राप्तवान् च। तत्र सः कश्यपनामकस्य कस्यचित् वृद्धस्य गृहे आश्रयं प्राप्तवान्। तस्य वृद्धस्य पौत्री काचित् आसीत्। सः वृद्धः अपि सङ्गीतविद्वान् एव। सङ्गीतस्पर्धार्थं देवशर्मा राजधानीं प्रति प्रस्थितः इत्यंशं ज्ञात्वा गायतु इति तम् उक्तवान् कश्यपः। तदनुगुणं गीतवान् देवशर्मा। देवशर्मणः गीतं श्रुत्वा नितरां सन्तुष्टः कश्यपः तम् आलिङ्गितवान्। अहं भवतः पितामहस्य विषयं श्रुतवान् अस्मि। सङ्गीतक्षेत्रे तत्सदृशः विद्वान् अपरः कोऽपि नास्ति इति उक्त्वा क्षणं यावत् विचिन्त्य, अहम् अपि कश्चित् अपूर्वं रागं जानामि इति उक्तवान् कश्यपः। अनन्तरं तस्य रागस्य कथाम् आरब्धवान् च। अहं गुरुकुले पठामि स्म। एकदा समिधः निमित्तम् अहम् अरण्ये अटन् आसम्। तदा अहं कस्यचित् मधुरं स्वरं श्रुतवान्। आरम्भे कस्यचित् पक्षिणः स्वरः इति अहं चिन्तितवान्।
अनन्तरम् अभासत यत् सहस्रभ्रमणानां झेङ्कारस्वरः एषः इति। अहं कुतूहलेन तं स्वरम् अनुसृत्य गच्छन् कस्यचित् मुनेः आश्रमं प्राप्तवान्। तत्र मुनेः पुत्री पुष्पमालां रचयन्ती तन्मयतया गायन्ती आसीत्। मम आगमनं दृष्ट्वा सा गानं स्थगितवती। मम जीवने कदापि तादृशम् अपूर्वं सङ्गीतं मया न श्रुतम् आसीत्। अतः अहं मुनिं नमस्कृत्य तं रागं मां पाठयतु इति प्रार्थितवान्। तदा मुनिः मां गानविषयम् उक्तवान्। वत्स, एषः लोकातीतः अपूर्वः रागः अस्ति। सामान्यतः 500 शतकेभ्यः पूर्वम् अस्माकं पूर्वजः कश्चित् गन्धावृतपर्वतस्य उपरि तपः कर्तुं गतवान् आसीत्। एकदा तपः कुर्वता तेन अश्रुतपूर्वस्य रागस्य गीतं श्रुतम्। प्रजापालकनामकः कश्चित् गन्धर्वः तद्गीतं गायन् आकाशात् तत्रैव स्थितस्य सरोवरस्य समीपम् अवतीर्णवान्। अस्माकं पूर्वजः तत् श्रुत्वा तन्मयः सन् गन्धर्वम् उक्तवान्, महानुभाव, इदानीं येन रागेण भवता गीतं सः रागः अपूर्वः अस्ति। एकवारम् एव श्रुत्वा अहं तं रागं कण्ठस्थीकृतवान्। कृतज्ञः अहम् इति। एतस्मात् कुपितः गन्धर्वः, भवान् यत् उक्तवान् तत् सत्यमस्ति, परन्तु एतं रागं यदि भवान् अन्ये पाठयिष्यति तर्हि तत्क्षणे एव भवता सः रागः विस्मृतः भविष्यति इति शापं दत्त्वा ततः अदृश्यतां गतः। एवं प्रकारेण तं गन्धर्वरागं मम वंशे पारम्परिकक्रमेण कश्चित् जानाति एव। एवं कथाम् उक्त्वा कश्यपः, वत्स, अहं यं रागं जानामि तं ज्ञातुम् अन्यस्य कस्यापि अवकाशः एव नास्ति। एतं रागं यः गायति तं महाराजः निश्चयेन आस्थानसङ्गीतपण्डितस्थाने नियोजयिष्यति इति वदन् गन्धर्वरागस्य किञ्चित् आलापनं कृत्वा स्थगितवान्। तस्य रागालापनसमये देवशर्मा तन्मयः आसीत्। तादृशं मधुरं सङ्गीतं देवशर्मा इतः पूर्वं कदापि न श्रुतवान् आसीत्। सः कश्यपं नमस्कुर्वन्, स्वामी, भवान् मध्ये एव किमर्थं गानं स्थगितवान्? एतस्य रागस्य लक्षणं किम्? स्वरयोजनं कथम्? सम्पूर्णम् आलापनं करोतु तावत् इति प्रार्थितवान्। वत्स, त्वरां मा करोतु। यदि तं रागं भवन्तं बोधयिष्यामि तर्हि अनुक्षणम् एव अहं तं रागं विस्मरिष्यामि। सङ्गीतम् एव मम सम्पत्तिः अस्ति। मम पौत्र्याः विवाहदायित्वं मम अस्ति इति वदन् कश्यपः दूरे स्थितां पौत्रीं दर्शितवान्। तदा लज्जिता पौत्री गृहस्य अन्तः गतवती। देवशर्मा क्षणं यावत् विचिन्त्य, स्वामी, राजधानीगमनार्थं 3 दिनानि अवशिष्टानि सन्ति। अहं किञ्चित् विषयं विस्मृतवान्, अतः मम ग्रामं गत्वा आगमिष्यामि इति वदन् ग्रामं प्रति प्रस्थितवान्। कश्यपस्य रागालापनम् एव देवशर्मणः कर्णयोः गुञ्जति स्म। तस्य रागस्य लक्षणं कुत्रापि लभ्यते वा इति सः गृहे सर्वत्र अन्विष्टवान्। पुरातनताळपत्राणि सर्वाणि दृष्टवान्, परन्तु तस्य प्रयत्नः व्यर्थः जातः। कश्यपः एकः एव तम् अपूर्वं रागं जानाति स्म। देवशर्मा पुनः कश्यपस्य समीपम् आगतवान्। कश्यपः देवशर्मणं पुरतः उपवेश्य यदा पौत्री वाद्यं वादयन्ती आसीत् तदा गन्धर्वरागेण गीतवान्। तस्य रागस्य लक्षणं बोधितवान् च। देवशर्मा
पुनः प्रयत्नं कृत्वा तेन रागेण गीतवान्। तत् श्रुत्वा कश्यपः तस्य पौत्री च स्तम्भीभूतौ। देवशर्मणः अपि पुनर्जन्म प्राप्तम् इव अभवत्। तस्य मुखम् अपि प्रकाशमानं दृश्यते स्म। देवशर्मणः आनन्दम् उद्वेगं च दृष्ट्वा कश्यपस्य पौत्री उक्तवती, मम पितामहः मम निमित्तम् एव सङ्गीतसम्पत्तिं रक्षितवान् इव मम पुत्रीं यः वृणोति तमेव अपूर्वं रागं बोधयिष्यामि इति सूचयन् इव च भवता सह सम्भाषणं कृतवान् अस्ति। भवान् यदा ग्रामं प्रति गतवान् आसीत् तदा मम विवाहविषयं मा गोपयतु इति पितामहम् अहम् उक्तवती। तत् वचनं पितामहः अङ्गीकृतवान् अस्ति। अतः भवान् मां परिणयेत् एव इति नियमः नास्ति इति। भवत्याः परिणये मम कापि आपत्तिः नास्ति। भवत्याः तादृशी आपत्तिः अस्ति चेत् सूचयतु, यतः अहं तु सङ्गीतस्पर्धार्थं राजधानीं न गमिष्यामि इति निश्चितवान् इति हसन् उक्तवान् देवशर्मा। वेतालः एवं कथां समाप्य अवदत्, हे राजन्, लौकिकसुखार्थं कीर्तेः प्राप्त्यर्थं च देवशर्मा सङ्गीतस्पर्धायां भागं गृहीत्वा आस्थानविद्वान् भवितुम् इष्टवान् खलु। अतः एव सः कश्यपस्य द्वारा अपूर्वं गन्धर्वरागं ज्ञातवान्। पितामहः रागं बोधितवान् इति कारणतः कश्यपस्य पौत्री अपि स्वविवाहविषये देवशर्मणः निर्बन्धं न कृतवती। तथापि देवशर्मा राजधानीगमनविचारं किमर्थं परित्यक्तवान्? गृहस्य जीवनस्य साधकबाधकं विस्मृत्य मानसिकदौर्बल्यकारणतः विशिष्टं रागं ज्ञात्वा अपि स्पर्धार्थं गमनस्य विचारं देवशर्मा परित्यक्तवान् यत् तत् तस्य अज्ञानम् एव खलु द्योतयति। मम एतेषां सन्देहानाम् उत्तरं जानन् अपि यदि न वदेत् तर्हि भवतः शिरः सहस्रधा भग्नं भवेत् इति। तदा मौनं स्थातुम् अशक्तः त्रिविक्रमः, यः उत्तमः कलावित् सः लौकिकसुखार्थं धनसम्पत्तेः निमित्तं वा स्पर्धायां भागं न वहति। देवशर्मणः सङ्गीतविदुषां वंशः, तस्य पितामहः प्रपितामहः चापि राजाश्रयं न इष्टवन्तौ आस्ताम्। तादृशकुटुम्बे देवशर्मा जन्म प्राप्य सङ्गीतस्पर्धायां भागं गृहीत्वा आस्थानविद्वान् भवितुं यत् इष्टवान् तत् तस्य बलहीनतां दर्शयति इति तु सत्यमेव। परन्तु कश्यपस्य द्वारा गन्धर्वरागं श्रुत्वा अपूर्वानन्दं यदा सः अनुभूतवान् तदा सः चिन्तितवान् यत् अपूर्वरागेण स्पर्धायां गीत्वा अन्येषां कृते तस्य दानम् अपराधः इति। कलोपासकः आत्मानन्दम् एव सर्वश्रेष्ठं भावयति। यदा आत्मानन्दः प्राप्यते तदा सः अन्यविधलाभान् सर्वान् तृणाय मन्यते। देवशर्मा तु श्रेष्ठः कलावित्। अतः एव सः आत्मानन्दस्य प्राप्तेः अनन्तरम् अन्यप्रयोजनानां प्राप्तौ अनिच्छां प्रकटितवान् यत् तत् सर्वथा उचितम् अस्ति। देवशर्मणः मानसिकदौर्बल्यम् इति चिन्तनं तु अनुचितम् एव इति उक्तवान्। एवं वदता त्रिविक्रमेण मौनभङ्गः कृतः आसीत्। अतः शवान्तर्गतः वेतालः ततः अदृश्यः भूत्वा पुनः वृक्षस्य शाखायाम् अवलम्बितवान्। कथा समाप्ता।